श्रीभगवानुवाच इमं विवस्वते विवस्वतियोगम् प्रोक्तवानहमव्ययम् विवस्वान्मनविप्रह मनुरिक् श्वाकवेइ 브వీత్ నాలుగవ అధ్యాయము రెండవ శ్లోకము ఏవం పరం పరాప్తమ్ ౮మం రాజశయో విదుహు सकाले निह महता योगो नष्टः परन्तपा नालगव अध्यायमु मूडव श्लोकम् स एव मयातेद्यः प्रोक् तः पुरातनः भक्तोऽसिमे सखा चेति रहस्यं ह्येतदुत्तमम् नालगव अध्यायमु नागव श्लोकमु अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमे त्वमादौ प्रोक्तवानिति नालगव अध्यायमु ऐदवश्लोकं श्रीभगवानुवाच बहूनि व्यतीतानि जन्मानि तव चार्जुन तान्यहं सर्वाणि न त्वं वेत्थपरन्तप नागव अध्यायमु आरव अजो अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया नालगव अध्यायमु एडव श्लोकमु यदा यदा हि धर्मस्य ्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् नालगव अध्यायमु एदव श्लोकमु त्राणाय साधूनां विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे नालगव अध्यायमु तमिदव श्लोकम् जन्म च मे दिव्यम् एवं यो वृत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्मा नीति मामेति सोऽर्जुना नालगव अध्यायमु पदवश्लोकमुतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा Puta madhava magata. Ha.